अथातो धूमपानविधिमध्यायं व्याख्यास्यामः। इति हस्माहुरात्रेयादयो महर्षयः जत्रूर्ध्वकफवातोऽथ विकाराणामजन्मने उच्छेदाय च जातानां पिबेद्धूमं सदात्मवान् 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 स्निग्धो मध्यः स तीक्ष्णश्च वाते वातकफे योज्यो न रक्तपित्तार्ति विरिक्तोदरमेहिषु स्निग्धो मध्यः स तीक्ष्णश्च वाते वातकफे स्निग्धो मध्यः स तीक्ष्णश्च वातकफे योज्यो न रक्तपित्तार्ति विरिक्तोदरमेहिषु स्निग्धो मध्यः स तीक्ष्णश्च वाते वातकफे योज्यो न रक्तपित्तार्ति विरिक्तोदरमेहिषु स्निग्धो मध्यः स तीक्ष्णश्च वाते वातकफे योज्यो न रक्तपित्तार्ति विरिक्तोदरमेहिषु तिमिरोध्वानिलाध्मान रोहिणी दत्तबस्तिषु मत्स्यमद्यदधिक्षीर शौद्रस्नेहविशाशिषु तिमिरोध्वानिलाध्मान रोहिणी दत्तबस्तिषु मत्स्यमद्यदधिक्षीर क्षौद्रस्नेहविशाशिषु तिमिरोध्वानिलाध्मान रोहिणी दत्तबस्तिषु मत्स्यमद्यदधिक्षीर क्षौद्रस्नेहविशाशिषु तिमिरोध्वानिलाध्मान रोहिणी दत्तबस्तिषु मत्स्यमद्यदधिक्षीर क्षौद्रस्नेहविशाशिषु शिरस्य भिहते पाण्डु रोगे जागरिते निशि रक्तपित्तान्ध्यबाधर्य तृण्मूर्च्छामदमोहकृत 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 धूमो कालेति पीतो वा तत्र शीतो विधिर्हितः श्रुतजृम्भितविन्मूत्र स्त्रीसेवाशस्त्रकर्मणाम् धूमो कालेति पीतो वा तत्र शीतो विधिर्हितः
धूमो कालेति पीतो वा तत्र शीतो विधिर्हितः श्रुतजृम्भितविन्मूत्रस्त्रीसेवाशस्त्रकर्मणाम् श्रुतजृम्भितविन्मूत्रस्त्रीसेवाशस्त्रकर्मणाम् धूमो कालेति पीतो वा तत्र शीतो विधिर्हितः श्रुतजृम्भितविन्मूत्रस्त्रीसेवाशस्त्रकर्मणाम् धूमो कालेति पीतो वा तत्र शीतो विधिर्हितः श्रुतजृम्भितविन्मूत्रस्त्रीसेवाशस्त्रकर्मणाम् हासस्य दन्तकाष्ठस्य धूममन्ते पिबेन्मृदुम् कालेष्वेषु निशाहार नावनान्ते च मध्यमम् हासस्य दन्तकाष्ठस्य धूममन्ते पिबेन्मृदुम् कालेष्वेषु निशाहार नावनान्ते च मध्यमम् हासस्य दन्तकाष्ठस्य धूममन्ते पिबेन्मृदुम् कालेष्वेषु निशाहार नावनान्ते च मध्यमम् हासस्य दन्तकाष्ठस्य धूममन्ते पिबेन्मृदुम् कालेष्वेषु निशाहार नावनान्ते च मध्यमम् निद्रानस्याञ्जनस्नान छर्दितान्ते विरेचनम् बस्तिनेत्रसमद्रव्यम् त्रिकोशं कारयेद्रुजु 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 मूलाग्रेऽङ्गुष्ठकोलास्थि प्रवेशं धूमनेत्रकम् तीक्ष्णस्नेहनमध्येषु त्रीणि चत्वारि पञ्च च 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 अङ्गुलानां क्रमात् पातुः प्रमाणेनाष्टकानि तत् ऋजूपविष्टस्तच्चेता विवृतास्यस्त्रिपर्ययम् अङ्गुलानां क्रमात् पातुः प्रमाणेनाष्टकानि तत् ऋजूपविष्टस्तच्चेता विवृतास्यस्त्रिपर्ययम् अङ्गुलानां क्रमात् पातुः प्रमाणेनाष्टकानि तत् ऋजूपविष्टस्तच्चेता विवृतास्यस्त्रिपर्ययम् अङ्गुलानां क्रमात् पातुः प्रमाणेनाष्टकानि तत् ऋजूपविष्टस्तच्चेता विवृतास्यस्त्रिपर्ययम्
पिधाय छिद्रमेकैकम् पिधाय छिद्रमेकैकम् धूमं नासिकया पिबेत् धूमं नासिकया पिबेत् प्राक्पिबेन्नासयोत्क्लिष्टेत् प्राक्पिबेन्नासयोत्क्लिष्टे दोषे घ्राणशिरो गते दोषे घ्राणशिरो गते पिधाय छिद्रमेकैकं धूमं नासिकया पिबेत् पिधाय छिद्रमेकैकं धूमं नासिकया पिबेत् प्राक्पिबेन्नासयोत्क्लिष्टे दोषे घ्राणशिरो गते प्राक्पिबेन्नासयोत्क्लिष्टे दोषे घ्राणशिरो गते पिधाय छिद्रमेकैकं धूमं नासिकया पिबेत् प्राक्पिबेन्नासयोत्क्लिष्टे दोषे घ्राणशिरो गते पिधाय छिद्रमेकैकं धूमं नासिकया पिबेत् प्राक्पिबेन्नासयोत्क्लिष्टे दोषे घ्राणशिरो गते उत्क्लेशनार्थं वक्त्रेण विपरीतं तु कंठगे विपरीतं तु कंठगे मुखेनैवोद्वमेद्धूमं नासया दृग्विघातकृत् उत्क्लेशनार्थं वक्त्रेण विपरीतं तु कंठगे उत्क्लेशनार्थं वक्त्रेण विपरीतं तु कंठगे मुखेनैवोद्वमेद्धूमं नासया दृग्विघातकृत् मुखेनैवोद्वमेद्धूमं नासया दृग्विघातकृत् उत्क्लेशनार्थं वक्त्रेण विपरीतं तु कंठगे मुखेनैवोद्वमेद्धूमं नासया दृग्विघातकृत् उत्क्लेशनार्थं वक्त्रेण विपरीतं तु कंठगे मुखेनैवोद्वमेद्धूमं नासया दृग्विघातकृत् आक्षेपमोक्षैः पातव्यः धूमस्तु त्रिस्त्रिभिस्त्रिभिः अह्नः पिबेत् सकृत्स्निग्धम् द्वैर्मध्यं शोधनं परम् आक्षेपमोक्षैः पातव्यो धूमस्तु त्रिस्त्रिभिस्त्रिभिः अह्नः पिबेत् सकृत्स्निग्धं द्वैर्मध्यं शोधनं परम् आक्षेपमोक्षैः पातव्यो धूमस्तु त्रिस्त्रिभिस्त्रिभिः अह्नः पिबेत् सकृत्स्निग्धं द्वैर्मध्यं शोधनं परम् आक्षेपमोक्षैः पातव्यो धूमस्तु त्रिस्त्रिभिस्त्रिभिः अह्नः पिबेत् सकृत्स्निग्धं द्वैर्मध्यं शोधनं परम् त्रिश्चतुर्वामृदौ तत्र द्रव्याण्यगुरुगुग्गुलु मुस्तस्थौणेयशैलेय नलदोषीरवालकम् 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 वराङ्गकौन्ती मधुक बिल्वमज्जैलवालुकम् श्रीवेष्टकं सर्जरसः ध्यामकं मदनं प्लवम् वराङ्गकौन्ती मधुक बिल्वमज्जैलवालुकम्
श्रीवेष्टकं सर्जरसोऽध्यामकं मदनं प्लवम् श्रीवेष्टकं सर्जरसोऽध्यामकं मदनं प्लवम् वराङ्गकौन्ती मधुकबिल्वमज्जैलवालुकम् श्रीवेष्टकं सर्जरसोऽध्यामकं मदनं प्लवम् वराङ्गकौन्ती मधुकबिल्वमज्जैलवालुकम् श्रीवेष्टकं सर्जरसोऽध्यामकं मदनं प्लवम् शल्लकी कुङ्कुमं माषाः शल्लकी कुङ्कुमं माषाः यवाः कुन्दुरुकस्तिलाः यवाः कुन्दुरुकस्तिलाः स्नेहः फलानां साराणां स्नेहः फलानां साराणां मेदो मज्जावसाघृतम् मेदो मज्जावसाघृतम् शल्लकी कुङ्कुमं माषा यवाः कुन्दुरुकस्तिलाः शल्लकी कुङ्कुमं माषा यवाः कुन्दुरुकस्तिलाः स्नेहः फलानां साराणां मेदो मज्जावसाघृतम् स्नेहः फलानां साराणां मेदो मज्जावसाघृतम् शल्लकी कुङ्कुमं माषा यवाः कुन्दुरुकस्तिलाः स्नेहः फलानां साराणां मेदो मज्जावसाघृतम् शल्लकी कुङ्कुमं माषा यवाः कुन्दुरुकस्तिलाः स्नेहः फलानां साराणां मेदो मज्जावसाघृतम् शमने शल्लकीलाक्षात् शमने शल्लकीलाक्षा पृथ्वीकाकमलोत्पलम् पृथ्वीकाकमलोत्पलम् न्यग्रोधोदुम्बराश्वत्थ न्यग्रोधोदुम्बराश्वत्थ लक्षरोध्रत्वचःसितात् लक्षरोध्रत्वचःसिता शमने शल्लकीलाक्षा पृथ्वीकाकमलोत्पलम् शमने शल्लकीलाक्षा पृथ्वीकाकमलोत्पलम् न्यग्रोधोदुम्बराश्वत्थ लक्षरोध्रत्वचःसिता न्यग्रोधोदुम्बराश्वत्थ लक्षरोध्रत्वचःसिता शमने शल्लकीलाक्षा पृथ्वीकाकमलोत्पलम् न्यग्रोधोदुम्बराश्वत्थ लक्षरोध्रत्वचःसिता शमने शल्लकीलाक्षा पृथ्वीकाकमलोत्पलम् न्यग्रोधोदुम्बराश्वत्थ लक्षरोध्रत्वचःसिता यष्टिमधुसुवर्णत्वक् यष्टिमधुसुवर्णत्वक् पद्मकं रक्तयष्टिका पद्मकं रक्तयष्टिका गन्धाश्चाकुष्ठतगराः गन्धाश्चाकुष्ठतगराः तीक्ष्णे ज्योतिष्मती निशात् तीक्ष्णे ज्योतिष्मती निशा यष्टिमधुसुवर्णत्वक् पद्मकं रक्तयष्टिका यष्टिमधुसुवर्णत्वक् पद्मकं रक्तयष्टिका गन्धाश्चाकुष्ठतगरास्तीक्ष्णे ज्योतिष्मती निशात् गन्धाश्चाकुष्ठतगरास्तीक्ष्णे ज्योतिष्मती निशा यष्टिमधुसुवर्णत्वक् पद्मकं रक्तयष्टिका गन्धाश्चाकुष्ठतगरास्तीक्ष्णे ज्योतिष्मती निशात् यष्टिमधुसुवर्णत्वक् पद्मकं रक्तयष्टिका गन्धाश्चाकुष्ठतगरास्तीक्ष्णे ज्योतिष्मती निशा दशमूलमनोह्वालम् दशमूलमनोह्वालम् लाक्षाश्वेताफलत्रयम् लाक्षाश्वेताफलत्रयम् गन्धद्रव्याणि तीक्ष्णानि गन्धद्रव्याणि तीक्ष्णानि गणो मूर्धविरेचनः गणो मूर्धविरेचनः दशमूलमनोह्वालम् लाक्षाश्वेताफलत्रयम् दशमूलमनोह्वालम् लाक्षाश्वेताफलत्रयम् गन्धद्रव्याणि तीक्ष्णानि गणो मूर्धविरेचनः गन्धद्रव्याणि तीक्ष्णानि गणो मूर्धविरेचनः दशमूलमनोह्वालम् लाक्षाश्वेताफलत्रयम् गन्धद्रव्याणि तीक्ष्णानि गणो मूर्धविरेचनः दशमूलमनोह्वालम् लाक्षाश्वेताफलत्रयम् गन्धद्रव्याणि तीक्ष्णानि गणो मूर्धविरेचनः
जले स्थिता महोरात्रम् जले स्थिता महोरात्रम् इषीकां द्वादशाङ्गुलाम् इषीकां द्वादशाङ्गुलाम् पिष्टैर्धूमौषधैरेवम् पिष्टैर्धूमौषधैरेवम् पञ्चकृत्वः प्रलेपयेत् पञ्चकृत्वः प्रलेपयेत् जले स्थिता महोरात्रमिषीकां द्वादशाङ्गुलाम् जले स्थिता महोरात्रमिषीकां द्वादशाङ्गुलाम् पिष्टैर्धूमौषधैरेवम् पञ्चकृत्वः प्रलेपयेत् पिष्टैर्धूमौषधैरेवम् पञ्चकृत्वः प्रलेपयेत् जले स्थिता महोरात्रमिषीकां द्वादशाङ्गुलाम् पिष्टैर्धूमौषधैरेवम् पञ्चकृत्वः प्रलेपयेत् जले स्थिता महोरात्रमिषीकां द्वादशाङ्गुलाम् पिष्टैर्धूमौषधैरेवम् पञ्चकृत्वः प्रलेपयेत् वर्तिरङ्गुष्ठकस्थूला वर्तिरङ्गुष्ठकस्थूला यवमध्या यथा भवेत् यवमध्या यथा भवेत् छायाशुष्कां विगर्भां ताम् छायाशुष्कां विगर्भां ताम् स्नेहाभ्यक्तां यथा यथम् स्नेहाभ्यक्तां यथा यथम् वर्तिरङ्गुष्ठकस्थूला यवमध्या यथा भवेत् वर्तिरङ्गुष्ठकस्थूला यवमध्या यथा भवेत् छायाशुष्कां विगर्भां तां स्नेहाभ्यक्तां यथा यथम् छायाशुष्कां विगर्भां तां स्नेहाभ्यक्तां यथा यथम् वर्तिरङ्गुष्ठकस्थूला यवमध्या यथा भवेत् छायाशुष्कां विगर्भां तां स्नेहाभ्यक्तां यथा यथम् वर्तिरङ्गुष्ठकस्थूला यवमध्या यथा भवेत् छायाशुष्कां विगर्भां तां स्नेहाभ्यक्तां यथा यथम् धूमनेत्रार्पितां पातुम् धूमनेत्रार्पितां पातुम् अग्निप्लुष्टां प्रयोजयेत् अग्निप्लुष्टां प्रयोजयेत् धूमनेत्रार्पितां पातुमग्निप्लुष्टां प्रयोजयेत् धूमनेत्रार्पितां पातुमग्निप्लुष्टां प्रयोजयेत् शरावसम्पुटच्छिद्रे शरावसम्पुटच्छिद्रे नाडीं यस्य दशाङ्गुलाम् नाडीं यस्य दशाङ्गुलाम् अष्टाङ्गुलां वा वक्त्रेण अष्टाङ्गुलां वा वक्त्रेण कासवान् धूममापिबेत् कासवान् धूममापिबेत् शरावसम्पुटच्छिद्रे नाडीं यस्य दशाङ्गुलाम् शरावसम्पुटच्छिद्रे नाडीं यस्य दशाङ्गुलाम् अष्टाङ्गुलां वा वक्त्रेण कासवान् धूममापिबेत् अष्टाङ्गुलां वा वक्त्रेण कासवान् धूममापिबेत् शरावसम्पुटच्छिद्रे नाडीं यस्य दशाङ्गुलाम् अष्टाङ्गुलां वा वक्त्रेण कासवान् धूममापिबेत् शरावसम्पुटच्छिद्रे नाडीं यस्य दशाङ्गुलाम् अष्टाङ्गुलां वा वक्त्रेण कासवान् धूममापिबेत् कासश्वासः पीनसो विस्वरत्वम् कासश्वासः पीनसो विस्वरत्वम् पूतिर्गन्धः पाण्डुताकेशदोषः पूतिर्गन्धः पाण्डुताकेशदोषः कर्णास्याक्षिस्रावकण्वर्तिजाड्यम् कर्णास्याक्षिस्रावकण्वर्तिजाड्यम् तन्द्राहित्वा धूमपं न स्पृशन्ति तन्द्राहित्वा धूमपं न स्पृशन्ति कासश्वासः पीनसो विस्वरत्वम् पूतिर्गन्धः पाण्डुताकेशदोषः कासश्वासः पीनसो विस्वरत्वम् पूतिर्गन्धः पाण्डुताकेशदोषः कर्णास्याक्षिस्रावकण्वर्तिजाड्यम् तन्द्राहित्वा धूमपं न स्पृशन्ति
कर्णास्याक्षिस्रावकण्वर्तिजाड्यम् तन्द्राहित्वा धूमपं न स्पृशन्ति कासश्वासः पीनसो विस्वरत्वम् पूतिर्गन्धः पाण्डुताकेशदोषः कर्णास्याक्षिस्रावकण्वर्तिजाड्यम् तन्द्राहित्वा धूमपं न स्पृशन्ति कासश्वासः पीनसो विस्वरत्वम् पूतिर्गन्धः पाण्डुताकेशदोषः कर्णास्याक्षिस्रावकण्वर्तिजाड्यम् तन्द्राहित्वा धूमपं न स्पृशन्ति इति श्रीवैद्यपतिसिंहगुप्तसूनुश्रीमद्वाग्भटविरचितायाम् अष्टाङ्गहृदयसंहितायाम् सूत्रस्थाने धूमपानविधिर्नामैकविंशतितमोऽध्यायः।